ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते श्रौत्रार्हन्ति च नैर्गुणैर्महर्षिभिर्हृदिवन्तोष्टुयमानोऽप्यगुणो विभ्रविजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकीप्रक्रियां पठन्तः स्मः। अत्र तृतीयस्य अध्यायस्य अस्माकं क्रमे पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र सर्वादौ आत ऐ इति विगतपाठे यत् सूत्रमारब्धमासीत् तत्र सैद्धान्तिकाः केचन विचाराः कृताः। तद्यथा नाम आताम् इत्याकारस्य ऐकारः भवति, विधिसामर्थ्यात् आटः ऐत्वं न, अन्यथा हि ऐटमेव विदध्यात् इत्युक्तं। यो यजाति यजात इति यजात इति तत्र पठितं। ततः यो यजाति यजात इति सत्यम् इदं जातं वैतोऽन्यत्र इति पठितं। लेट एकारस्य ऐ स्याद्वा इति सूत्रस्य अर्थः दृष्टः। अपि च आत ऐ इत्यस्य विषयं विना अन्यत्र इत्यस्य इदं व्याख्यानम् अत्र ग्रन्थकर्त्रा कृतं। ततः पशूनामीशै ग्रहा गृह्यान्ते अन्यत्र किं सुप्रयसामादयैते इति इमानि उदाहरणान्तराणि अपि दृष्टानि। ततः उपसंवादाशङ्कयोश्च इति सूत्रं पठितं। पणबन्धे आशङ्कायां च लेट् स्यात् इति सूत्रस्य अर्थः दृष्टः। अहमेव पशूनामीशै ईशै इति उदाहरणं तत्र साधितं। नेज्जिह्या न इत् जिह्मायन्त्यो नरकं पताम इति पतामिति उदाहरणान्तरं दृष्टं। ततः अग्रिमसूत्रे अनुवृत्तिसौकर्यदृष्ट्या पूर्वं पठितं सूत्रं स्मारितं। हलः श्नः शानद्धौ इति सूत्रम् अग्रे पठितं। छन्दसि शायजपि अपिशब्दात् छानच् इति उक्तं। हृग्रहोर्भच्छन्दसि इति वार्तिकमग्रे पठितं। हकारस्य भत्वम् एतेन क्रियते। गृभाय जिह्वया मधु बधानदेव सवितः इति तत्र उदाहरणं दृष्टं। गृभाय इति बधान इति बधान इत्यत्र अनिदिताम् इति बध्नातेर्नलोपः भवति इत्युक्तं। गृभ्णामिते इति हृग्रहोर्भच्छन्दसि इति भत्वस्य उदाहरणान्तरं दृष्टं। मध्वा जभार इति च दृष्टं। ततः अग्रिमं सूत्रं पठितमस्माभिः। व्यत्ययो बहुलं, विकरणानां बहुलं व्यत्ययः स्यात् छन्दसि इति सूत्रस्य अर्थः दृष्टः। आण्डाशुष्णस्य भेदति इति व्यत्ययेन साधितं। श्नमः विषये शपः प्रवृत्त्या भिनत्तीति प्राप्ते इति तत्र उक्तमेव। जरसा मरते पतिः म्रियते इति प्राप्ते इन्द्रो वस्तेन नेषतु, एवं खलु। नयतु इति भवति वस्तुतः, नेषतु इति व्यत्ययेन भवति इत्युक्तं। विकरणद्वयस्य समावेशेन नयतेर्लोट् शप्सिपौ द्वौ विकरणौ क्व नेषतु इत्यत्र। ततः इन्द्रेण युजा तरुषेम वृत्रं तरेम इत्यर्थः। ततः उक्तं तरतेर्विद्यादौ लिङ् उः शप् सिप् च इति त्रयो विकरणाः, त्रयः विकरणप्रत्ययाः भवन्ति इत्युक्तम्। तदनन्तरं व्यत्ययो बहुलमित्यत्र बहुलग्रहणसामर्थ्यात् तत्र अन्यविधः अपि व्यत्ययाः भवन्ति इति एकया भाष्यकारिकया अस्माभिः पठितं। सुप्तिमुपग्रहलिङ्गनराणां कालहलच्छ्वरकर्तृयाञ्च व्यत्ययमिच्छन्ति शास्त्रकृतेषां सोऽपि च सिद्ध्यति बाहुलकेन इति तत्र एषा भाष्यकारिका अस्माभिः पठिता।
ततः क्रमशः अस्माभिः सामान्येन एतेषां व्यत्ययानां परिचयः प्राप्तः। किञ्च अत्र वस्तुतः एते एकादशप्रकाराः व्यत्ययस्य परिगणिताः सन्ति इति च अस्माभिः दृष्टं। तत्र सुपव्यत्ययस्य उदाहरणं धुरिदक्षिणायाः इति पठितं। तत्र दक्षिणस्याम् इति प्राप्ते षष्ठी भवति, एवं खलु। तदुक्तं चषालङ्ये अश्वयूपाय तक्षति इति, नाम तिङां व्यत्ययः भवति। ये तक्षन्ति इति भवेत्, तदेव उक्तं तक्षन्ति इति प्राप्ते, परन्तु तक्षति इति एकवचने तत्र दृष्टं। ततः उपग्रहाख्यस्य व्यत्ययस्य उदाहरणं दृष्टम्। आदौ उपग्रहः नाम कः इति दर्शितम्। उपग्रहः परस्मैपदात्मनेपदे ब्रह्मचारिणमिच्छते, इच्छति इति प्राप्ते। वस्तुतः परस्मैपदं स्यात्, परन्तु व्यत्ययेन आत्मनेपदं भवति। ततः प्रतीपमन्य ऊर्भिः युध्यति, युध्यते इति प्राप्ते, नाम युध्यते इति भवेत्, परन्तु युध्यति इति कृतं तत्र। ततः मधोस्तृप्ता इवासते, मधुन इति प्राप्ते, नाम लिङ्गस्य व्यत्ययस्य इदम् उदाहरणान्तरं पठितं। ततः नरशब्देन प्रकृते पुरुषार्थः ग्राह्यः इत्युक्तं। तत्र अधासवीरैर्दशभिर्वियूयाः इति पठितं। वियूयादिति प्राप्ते, नाम प्रथमपुरुषः वस्तुतः भवेत्, परन्तु व्यत्ययेन मध्यमपुरुषः अत्र भवति इत्युक्तम्। इति एते तत्र पञ्च प्रकाराः विशिष्टाः व्यत्ययस्य बहुलग्रहणसामर्थ्यात् भाष्ये परिगणिताः ये सन्ति ते अस्माभिः अत्र दृष्टाः। इतोपि षण्णां प्रकाराणां विषये अग्रे अस्माभिः ज्ञातव्यं वर्तते। इति एतावान् विशेषः गते पञ्चमे पाठे प्रवृत्तः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। सुप्तिङिति शास्त्रकृतपाणिनिराचार्यः येषां सुप्रभृतीनां व्यत्ययमिच्छति, सोऽपि तथाविधो व्यत्ययो बाहुलकेन सिद्ध्यति, बहुलस्य भावो बाहुलकं मनोज्ञादित्वात् वै। तत्पुनः बहुलशब्दस्य प्रवृत्तिनिमित्तं बह्वर्थादानत्वं च शब्दौ हेतौ। ततः यस्मादेवम् उक्तप्रकारो व्यत्ययो बहुलग्रहणेनैव सिद्ध्यति, तस्मात् बहुलग्रहणं कृतमित्यर्थः इति तत्र उक्तम्। इति एतावत्पर्यन्तः व्याख्याभागः गते पाठे अस्माकं क्रमे प्रकृते प्रवृत्तः। ततः अधुना तावत् अस्माकं क्रमे वैदिकीप्रक्रिया इत्याख्यस्य प्रकरणस्य तृतीयस्य अध्यायस्य षष्ठः पाठः आरब्धः भवति। व्याख्याता अग्रे कथयति वियूया इति युमिश्रणे विपूर्वः आशिशीलिङ्। एतत्तु अस्माभिः पूर्वं पठितमेव। अस्तु, ततः अधुना अग्रे द्रष्टव्यम्। कालः, कालवाची प्रत्ययः इत्युक्तं। मूले पश्यन्तु, अग्रिमः व्यत्ययः षष्ठः व्यत्ययः भवति खलु, कालः इति नाम्ना यः उच्यमानः वर्तते। नाम कालवाची प्रत्ययः। ततः उच्यते श्वोऽग्निना धानस्यमानेन, श्वः अग्निना आधास्यमानेन इति अस्ति। सम्यक्। तत्र व्याख्याता अपि कथयति आधास्यमानेन इति।
आङ् पूर्वकात् दधातेः लृटः सद्वा इत्यनेन शानजादेशः स्यतासि इति स्यः विकरणप्रत्यय आने मुक् इति मुक् नाम आधास्यमानेन इत्यस्य रूपसिद्धिं कथयन् अस्ति। लुटो विषये लृट् इति अस्ति। श्वः श्वः अतएव श्वः इति अस्ति खलु तत्र, अतः तत्र लुटः प्रयोगः भवेत् वस्तुतः। श्वः अग्निना तत्र नाम लोट्लकारस्यैव प्रयोगः कर्तव्यः भवेत्, परन्तु प्रकृते तु लृट् प्रयुक्तः वर्तते। लृटः स्थाने सदादेशः अर्थात् शानजादेशः वर्तते इति भावः। अतः प्रकृते लोटः स्थाने लृटः प्रयोगः अयं व्यत्ययेन एव वर्तते। व्यत्ययो बहुनित्यत्र बहुलग्रहणसामर्थ्यात् यः प्रकृते कालगतः व्यत्ययः अस्ति सः व्यत्ययः अत्र उक्तः वर्तते। सम्यक्। अग्रे तत्र हलां व्यत्ययः एवं खलु। तमसोगा अदुक्षत् अधुक्षत् इति प्राप्ते इत्यस्ति। तर्हि पश्यन्तु, दुह प्रपूरणे इत्यस्य धातोः अधुक्षत् इति क्रियापदं वस्तुतः भवति। लुङ् भवति, अट् भवति, त इति प्रत्ययः भवति, चिलि इति विकरणप्रत्ययः आगच्छति, सचं सिचं प्रबाध्ये शर इगुतः दनिटक्सः इत्यनेन क्स भवति, अदुह स त तदा ङीति चैत्यनेन लघुपदगुणस्य निषेधः क्रियते, पुनः घत्वं भत्वं जष्त्वम् इत्यादिकं सर्वं कृत्वा अधुक्षत् इति भवति। तर्हि वेदे किं श्रूयते? तमसोगा अदुक्षत्। तर्हि तत्र धकारस्य दकारः व्यत्ययेन वर्तते इति भावः, अतः अदुक्षत् इति भवति तत्। सम्यक्। अयं हल् व्यत्ययः, हलः व्यत्ययः वर्तते। इदानीम् अग्रे स्वरव्यत्ययस्य विषये पश्यामः। मित्रवयं सूरयः मित्रावयं प्राप्ते इत्यस्ति। सम्यक्। मित्रवयमिति दीर्घस्य ह्रस्वव्यत्ययः। सम्यक्। नाम मित्रवयं सूरयः एवं खलु। अतः तत्र मित्र इति एकवचने वर्तते। तत्र वस्तुतः बहुवचने सामान्यतया नाम मित्रा वयम् इति भवति खलु। वयं मित्राः स्मः इति। तर्हि मित्रा इत्यत्र यः आकारः वर्तते तस्य स्थाने अकारः ह्रस्वः व्यत्ययेन भवति इति भावः। अतः मित्रवयञ्च सूरयः इत्यत्र मित्र इत्यत्र आकारस्य अवर्णः व्यत्ययेन जातः वर्तते। वस्तुतः अस्ति तत् बहुवचनमेव, अतः एव सूरयः इति बहुवचनत्वेन तत्र सङ्गतिः भवति। सम्यक्। दशमः व्यत्ययः वर्तते स्वरव्यत्ययः कारिकानुसारं। तत्र ग्रन्थकारः कथयति, व्याख्याता इङ्गितं करोति अग्रिमां पङ्क्तिं प्रति। स्वरव्यत्ययस्त्विति मूलं पश्यामश्चेत् स्वरव्यत्ययस्तु वक्ष्यते। नाम स्वरव्यत्ययः यः वर्तते सः तु अग्रे अस्माभिः वक्ष्यते इति। अधुना तद् स्वरप्रकरणे अग्रे वक्ष्यते। तद् व्याख्याता तत्र कथयति पश्यन्तु। गवामिव श्रीयसे इत्यत्र तुमर्थे सेसेन से इति किमपि अग्रे आगमिष्यति। इत्यनेन क्सेनि कृते इत्यादिर्नित्यमित्युदात्ते प्राप्ते व्यत्ययेन मध्योदात्तता। नाम व्यत्ययेन प्रकृते मध्योदात्तस्वरः भवति इति भावः। सम्यक्। तत्सर्वम् अग्रे स्वरव्यवस्थायां विस्तरेण वक्ष्यते। अतः सः स्वरव्यत्ययः सद्यः मूलेनोदाहृतः आगते उचिते काले उदाहरिष्यते। समीचीनं। ततः आम्, अन्तिमः व्यत्ययः नैव
नवमः स्वरव्यत्ययः आसीत् खलु, कर्तृव्यत्ययः। तत्र मूले कथ्यते कर्तृशब्दः कारकमात्रपरः। कर्तृशब्देन प्रकृते कारकं गृह्यते, कारकम् अवगन्तव्यं। तत् पूर्वमपि मया किञ्चित् संक्षेपेण उक्तमासीत्। इदमपि उक्तमासीत् यत् ग्रन्थकारः तदिदं सर्वं मूले स्वयमेव स्फुटीकरिष्यति। सम्यक्। ततः तथा च तद्वाचिनां कृत्तद्धितानां व्यत्ययः इति। कृत्तद्धितानां कथयति, तेन दीव्यति इत्यादौ विधीयमानानां ठगादीनां कर्तृत्वात् एवमुक्तं। न त्विह कारकवाचित्वेऽप्याग्रहः कृत्तद्धितमात्रे तात्पर्यात्। तथा च किमः विहितः अतिः, अतिप्रत्ययः यच्छब्दादपि भवति। त्वं वेत्थ यति ते जातवेदः विश्वे देवासौ मरुतो यतिष्ठन इति उदाहरणानि अन्यानि अपि उक्तानि। मूले किम् उदाहरणं दीयमानमस्ति तदादौ अवगच्छामः। तत्र अन्नादाय, व्याख्याता कथयति तत्र अन्नादाय अणविषये अच् इत्युक्तं। तत्र अन्नम् अत्ति इत्यन्नात् अन्नम् अत्ति इत्यन्नादः तस्मै अन्नादाय अन्ये कर्मण्युपपदे अदेः कर्मण्यणि प्राप्ते अच्, नाम कर्मणि अण् प्राप्तः, परन्तु प्रकृतसूत्रेण तत्र अच् विधीयते। सम्यक् इति अस्ति। तर्हि अन्नादाय इति प्रयोगः यः वर्तते तत्र अणि अचि च कः विशेषः? उभयथापि अयं प्रयोगः साधितुं शक्यते खलु। तदेव कथयति अणि कृते अन्न आदाय अचितु अन्न अदाय इति भावः। तर्हि कुतः अयं व्यत्यासः इति द्रष्टव्यं। नाम अवग्रहे विशेषः, नाम वेदे अवग्रहे विशेषः दृश्यते। तत्र किं भवति इति चेत् वेदे यदा अवग्रहत्वेन पाठः क्रियते पदपाठादिषु वा, तदा तत्र नाम यदा अच् प्रत्ययः भवति तदा चित्स्वरत्वं तु भवति इति एकः विषयः। अपि च अजन्तत्वेन अन्न अदाय एवं रीत्या अवगृह्यते शब्दः। अण्णन्तत्वेन तु अन्न आदाय इति भेदः भवति। अयं भेदः वैदिकः एव भवति, वेदे एव विशेषः भवति। अतः सः अयम् अत्र नाम कारकगतः विशेषः वर्तते। तथा च तद्वाचिनां कृतद्धितानां व्यत्ययः भवति। नाम यत् कारकं वर्तते तद्वाचिनः ये सन्ति कृदन्ताः अथवा तद्धिताः तेषां प्रकृते व्यत्ययः विवक्षितः वर्तते व्याख्यानात् इति। न तु अत्र कर्ता कर्मकरणम् इत्यादीनां मिथः तत्र व्यत्ययः भवति इति न। भाष्यादीन् ग्रन्थान् दृष्ट्वा प्रकृते ज्ञायते यत् कारकवाचिनः ये सन्ति कृत्तद्धिताः तेषां व्यत्ययः अत्र विवक्षितः भवति इति। अवग्रहे विशेषः भवति इति उक्तमेव अणविषये अच् प्रत्ययद्वारा। सम्यक्। वैदिकः अयं विषयः, तत्र विशेषतया अवग्रहस्य अयं विशेषो भवति। सम्यक्। ततः अग्रे पश्यामः। यङ् इति अन्तिमः व्यत्ययः अधुना अस्माकं पुरतः वर्तते, ञः व्यत्ययः। तत्र मया पूर्वमपि ईषदुक्तम् आसीत्, नाम अत्र प्रत्याहाराश्रयणं भवति। तद् कथयति अधुना मूले स्वयमेव। ञः यशब्दादारभ्य लिङ्ग्याशिष्यङ् इति ङकारेण प्रत्याहारः। कः यङ् तत्र नाम सार्वधातुके यक्
नाम यङः यशब्दादारभ्य नाम कारिकायां यः यङ् प्रत्ययः उक्तः वर्तते तत्र यः य अस्ति ततः सः अष्टाध्याय्यां सार्वधातुके यक् इत्यत्र दृश्यते खलु सः य ततः आरभ्य लिङ्याशिष्यङ् इत्यस्य ङकारं यावच्च प्रकृते प्रत्याहारः गृह्यते तेषां व्यत्ययः लिङ्याशिष्यमिति ङकारेण प्रत्याहारः अस्तु तेषां व्यत्ययः भेदतीत्यादि उक्तः एव नाम प्रकृते अस्मिन् यङ् प्रत्याहारे ये प्रत्ययाः वर्तन्ते तेषाम् अपि परस्परं व्यत्ययः भवति भेदति इत्यत्र दृष्टः खलु व्यत्ययः नाम श्नमः विषये अपि शप् प्रवर्तते व्यत्ययबलात् अतः सः उक्तः एव अस्ति तस्य पृथक्तया भिन्नम् उदाहरणं किमपि मया देयम् इति नास्ति इति अयं कथयति एवं खलु इति अस्ति व्यत्ययविषये कश्चन विशेषः अन्येपि विशेषाः सन्ति नाम वेदे एतादृशाः बहवः विशेषाः सन्ति वयं वेदमन्त्रान् पठन्तः एतादृशान् व्यत्ययान् तत्र कल्पयितुं द्रष्टुं शक्नुमः अत्र तु लाघवेन एकमेकम् उदाहरणं प्रदत्तं प्रदाय च दर्शितं नाम एवमेवं तत्र व्यत्ययः भवति व्यत्ययस्य स्वरूपं भवन्तः एवम् अवगन्तुं शक्नुवन्ति इति परन्तु पठितायाः अस्याः व्यत्ययविद्यायाः अन्यत्रापि यदा उपयोगः नाम क्रियेत यदि अस्माभिः तदा इतोपि अभ्यासः भवति अपि च तदा वेदमन्त्राणाम् अर्थस्य अवगमनाय सर्वथा तत्र भवति यतः अन्यथा एवं भवति खलु नाम कथं भोः अत्र यथा क्वचित् मित्र वयं सूरयः इति मित्र इति कथम् एकवचनं श्रूयते सम्बोधनं वा तद् अथवा किं वा कथम् अत्र सङ्गतिः कार्या इति चेत् तर्हि तत्र व्याकरणशास्त्रं नितान्तं निर्णयाय उपयोगी भवति उपकरोति च अस्तु एतावान् विशेषः व्यत्ययो बहुलम् इत्यत्र अस्माभिः पठितः अधुना वयम् अग्रिमं सूत्रं पठामः लिङ्ग्याशिष्यङ् इत्यस्ति लिङि सप्तम्यन्तं प्रथमं पदं भवति सूत्रे आशिषि इति अपि सप्तमीविभक्तेः एकवचनान्तम् अङ् इति च प्रथमान्तं भवति तत्र छन्दसि शायजपित्यतः छन्दसि इति अनुवर्तते व्यत्ययो बहुलमित्यतः बहुलमित्यनुवर्तते धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते तत्र सूत्रार्थं पश्यामः मूले आशिर्लिङि परे नाम आशीर्लिङ्लकारः यदा परतः भवति धातोः अङ् स्यात् छन्दसि धातोः अङ् इति प्रत्ययः भवति छन्दसः विषये सम्यक् लक्ष्यं वर्तते वोचेम इति व्याख्याता अपि कथयति वोचेमेति वचेराशीर्लिङ्गो मस् नाम मस् इति प्रत्ययः अङ् वच यासुटु इति आगमश्च भवति एवं खलु वचपरिभाषण समग्ररूपसिद्धिः स्मर्तव्या यदि तर्हि क्रमशः गन्तव्यं भवेत् तत्र आशीर्लिङ्गः स्थाने अत्र बहुवचनस्य उत्तमपुरुषस्य बहुवचने मस् इति प्रत्ययः भवति वच् मस् छन्दस्य वयथा इत्यनेन सार्वधातुकसंज्ञायां सत्यां कर्दृशप् इति शप् प्राप्तः भवति परन्तु तं बाधित्वा लिङ्ग्याशिष्यङ् इत्यनेन सूत्रेण अङ् इति प्रत्ययः भवति वच् मस् इत्यवस्थायां वच इत्यनेन सूत्रेण इत्यस्य आगमः भवति व च मस् गुणः भवति धातोः तत्र वोच मस् वोच मस् ततः यासुडागमः लिङ्गस्थलोपोऽनन्त्यस्य अतो ये लोपो योरोल् इत्यादिकं कृत्वा वोचेम
एवं खलु गुणः भवति अन्ते वोच इमस् इत्यवस्थायां नित्यङ्गितः इत्यनेन सकारलोपः वोचेम इति प्रयोगः तत्र जायते। ततः तदेव छन्दस्युभयथेति इति इतो सूत्रम् अग्रे यद्यपि आगच्छदस्ति पठनीयमस्ति। छन्दस्युभयथा इति सूत्रद्वयं वर्तते खलु। छन्दस्युभयथा इति तु सार्वधातुकसंज्ञाम् अपि करोति, परन्तु अन्यत् छन्दस्युभयथा इति सूत्रम् अधुना अस्माभिः पठिष्यते अग्रे अचिरेण भवतु नाम। एवञ्च वोचेम इत्यस्य रूपसिद्धिः सम्पन्ना। अधुना प्रकृते वार्तिकं किञ्चन वर्तते। दृशेरग्वक्तव्यः इत्यस्ति। दृशधातोः आशीर्लिङ्गि परतः अक् इति प्रत्ययः वक्तव्यः भवति। अकः अङ्गः पूर्वम् अङ् विहितः खलु, अत्र अक् अस्ति। तद् कित्वात् गुणाभावः द्रष्टव्यः। पितरञ्च दृशेयं मातरञ्च दृशेयम् इति प्रयोगः भवति। तत्र दिशिरप्रेक्षणे दृशि इति अवशिष्यते, मिप् इति प्रत्ययो भवति। तस्थस्थमिपान्तान्तं तामाः इति अनादेशः भवति। दृशं छन्दस्युभयथा इत्यनेन सार्वधातुकत्वात् शप् प्राप्तः, परन्तु दृशेरग्वक्तव्यः इति वार्तिकेन अक् इति प्रत्ययः भवति। दृश अम् दृश अम् यासुडु प्रस्मैपदेषु धात्वम् इत्यनेन यासुडु भवति। लिङ्गस्य लोपोऽन्त्यस्य अतो येयः या इत्यस्य इय इति भवति। तेन दृश इय अम् यरोपादिकं कृत्वा दृशेयं गुणः च भवति। दृशेयम् इति भवति। एवं खलु। ननु गुणस्य बाधः खलु कर्तव्यः अत्र। सः तु अङ्गा एव खलु वक्तुं शक्यः। किमर्थं तत्र अक् इति प्रत्ययः कर्तव्यः? यथा ककारन्निमित्तीकृत्य गुणः बाध्यते, दृशेयमित्यत्र दृ इति ऋवर्णस्य स्थाने गुणः न भवति, तदर्थं कित्करणम् इति। तस्य गुणस्य बाधः तु ङकारेणापि खलु कर्तुं शक्यते न वा इति चेत् तदर्थम् अग्रे उच्यते किम् अङि तु ऋदृशोङि गुणः इति गुणः स्यात्। अतः ऋदृशोङि गुणः इत्यनेन प्राप्तस्यापि गुणस्य बाधार्थम् अक् इति कित् अत्र विधीयमानः वर्तते। दृशेरग्वक्तव्यः इत्यनेन सूत्रेण इत्यनेन वार्तिकेन। अन्यथा तत्र गुणः ऋदृशोङि गुणः इत्यनेन यः गुणः सः गुणः प्रवर्तते चेत् इष्टं रूपं न लभ्येत इति एतदर्थम् इति कश्चन विशेषः प्रकृते भवति। अस्तु, अग्रिमं सूत्रम् अधुना पश्यामः। चतुर्थे पादे अधुना अग्रिमं सूत्रमुच्यमानं वर्तते। तत्रापि 17,100तमं सूत्रम् अग्रिमं भवति। तृतीयाध्यायस्य चतुर्थपादस्थं सूत्रम् छन्दस्युभयथा इत्यस्ति। तत्र छन्दसि इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। उभयथा इति व्यत्ययः भवति, क्षन्तव्यः अव्ययः भवति। क्षन्तव्यः नपुंसकलिङ्गे अव्ययशब्दः, व्यत्ययशब्दस्तु पुल्लिङ्गे, अव्ययशब्दः नपुंसकलिङ्गे अव्ययं भवति उभयथा इति। ततः सूत्रार्थः द्रष्टव्यः। मूले कथयति धात्वधिकारे उक्तः प्रत्ययः सार्वधातुकार्धधातुकोभयसंज्ञकः उभयसंज्ञः स्यात्। क्व छन्दसि वेदे, न तु सर्वत्र। लोके अपि यदि एषा व्यवस्था स्यात् तर्हि तु अनिष्टता स्यात्। तन्मा भूत् इत्येतदर्थं प्रकृते वेदे एव विशेषेण इदम् उभयथा व्यवस्था उच्यमाना वर्तते।
तृतीयाध्यायस्य चतुर्थपादस्य अन्तिमम् इदं सूत्रं भवति। अतः धात्वधिकारे यः कोऽपि प्रत्ययः उक्तः सः सार्वधातुकसंज्ञकः अपि भवति, आर्धधातुकसंज्ञकः अपि भवति। सम्यक् पश्यामः तर्हि किं साधनीयम् एतेन। ततः पूर्वं व्याख्याता किं कथयति। लिङ्गः सार्वधातुकसंज्ञाप्यस्तितेन यासुटः यादेशः वलिलोपः इति। कस्य लकारस्य अथवा कस्य प्रयोगस्य विषये अयं कथयन्नस्ति इति पश्यामः। सर्वादौ तु कथयति मूले पश्यामश्चेत् वर्धन्तु त्वा सुष्ठुतयः इति। तर्हि वर्धन्तु इति प्रयोगः प्रकृते साधनीयः इति भाति। वर्धन्तु त्वा सुष्ठुतयः वर्धयन्तु इत्यर्थः। मूले कथयति वर्धयन्तु इत्यर्थः। आर्धधातुकत्वान् निलोपः इति कथयति। अनिडादौ आर्धधातुके परतः निलोपः इत्युच्यते खलु। सः निलोपः वर्धयन्तु इति प्रयोगे जातः वर्तते, अतः वर्धन्तु इत्येव अवशिष्यते। इन्द्रं वर्धन्तु अप्तुरः कृण्वन्तो विश्वमार्यम्। इन्द्रं वर्धन्तो अप्तुरः वा वर्धन्तु अप्तुरः। मन्त्रांशः कश्चन स्मर्यमाणः अस्ति मया। अस्तु, तर्हि तदेव अत्र वृद्ध धातुः यः वर्तते तस्मात् हेतुमण्णिच कुर्मः यदि उपधः गुणञ्च कृत्वा वर्धि इति धातुं साधयामः। सनाद्यन्तधातुः इत्यनेन धातुसंज्ञा भवति। वर्धयन्तु इति प्रयोगः भवति। तत्र यदि णिच् गतः तर्हि निमित्तापाये नैमित्तिकस्याप्यपायः भवति। नाम तत्र गुणः वा अयादेशादिकं वा तत्सर्वं न तिष्ठति। अतः वर्ध अन्ति इत्यवस्थायाम् एरुः इत्यनेन अन्ति नाम झस्य अन्तादेशः भवति। अतः वर्धन्तु इत्येव तत्र लभ्यते। अतः निलोपः यः प्रकृते प्रवृत्तः सः णेर्णिटि इत्यस्य कारणात् प्रवृत्तः। यतः प्रकृते यः शप् अस्ति तस्य शपः सार्वधातुसंज्ञा तु भवत्येव, परन्तु छन्दस्युभयता इत्यनेन सूत्रेण आर्धधातुकसंज्ञकः अपि सः। अतः संज्ञाश्रितं कार्यं निलोपाख्यमपि प्रवृत्तं। तेन अनिडादौ आर्धधातुके परतः णेर्लोपः स्यात् इति यद् णेर्णिट् इत्यनेन उच्यते तत् कार्यम् अत्र प्रवृत्तम्। सम्यक् साक्षात् उक्तमेव मूलेपि आर्धधातुकत्वान् निलोपः। अग्रे पश्यामः। व्याख्याता कस्य प्रयोगस्य कृते इत्थं वदन् अस्ति तत्तु द्रष्टव्यं। नाम लिङ्गः सार्वधातुकसंज्ञाप्यस्ति तेन यासुटः इयादेशः वलिलोपः। कस्मिन् प्रयोगे इदं विचार्यमाणमस्ति इति पश्यामः। सद्यः अग्रिमं प्रयोगं पश्यामः। अग्रे प्रयोगः वर्तते विष्ण्विरे सार्वधातुकत्वात् श्नुः श्रुभावश्च इत्युक्तम्। एवं खलु। वस्तुतः लिटः अयं विषयः भवति। लिटः तु लिट् च इत्यनेन सूत्रेण आर्थधातुकत्वं खलु भवति। आर्थधातुकत्वं यदि स्यात् तर्हि प्रकृते श्नु इति विकरणप्रत्ययः शुभावश्च न स्यात्। एवं किल। यतः तत्र तु कः प्रयोगः भवति, विशुश्रुवतुः इति भवति। अपि च अत्र व्यत्ययो बहुलमित्यनेन आत्मनेपदस्य व्यत्ययः अपि द्रष्टव्यः। व्यत्ययेन प्रकृते आत्मनेपदविधानमपि अस्माभिः स्मर्तव्यम्। अतः विपूर्वकात् श्रुधातोः झ प्रत्ययः भवति। लिटस्तझयोरेषिरेच् इत्यनेन इरेच् भवति। विषु इरे इति जायते। छन्दस्य उभयतः इत्यनेन सार्वधातुसंज्ञा भवति इति कृत्वा श्रुवः श्रु च इत्यनेन श्नु इति विकरणप्रत्ययः अपि च श्रु इति आदेशः भवति। विष्णु इरे। एवं खलु। नकारस्य णत्वम् अपि च उकारस्य यण विष्ण्विरे इति प्रयोगः अत्र लभ्यते।
सम्यक्। एतत् छन्दस्युपहतः इत्यस्य कारणात् इत्थं प्रवृत्तं। सम्यक्। हुष्णोः सार्वधातुके इति यण् इत्यनेन प्रकृते यण् नाम प्रायः उवङ् प्राप्तः भवति, तस्य यण् अत्र भवति इति भावः। सम्यक्। ततः अग्रे तु तत्र आदृगमहनजनः कीनौ लिट् च इति यत् पूर्वं सूत्रं पठितं वर्तते, तस्य विषये चर्चाम् आरब्धवान् अस्ति ग्रन्थकारः। मूलं पश्यामश्चेत् विष्ण्विरे एतस्य विवरणानन्तरम् आदृगमहन इत्यतः पूर्वं च पाठः न दृश्यते। नाम व्याख्याता यद् वक्तुम् इच्छति, किं कथयति सः, लिङः सार्वधातुकसंज्ञाप्यः अस्ति, तेन यासुटः इयादेशः बलिलोपः इति। कस्य लिङः विषये तेन उच्यमानं वर्तते छन्दस्युभयतः इत्यत्र इति मूले मम सविधे पाठः न दृश्यमानः अस्ति। अतः किमुदाहरणमादाय व्याख्यात्रा इमाः पङ्क्तयः अत्र उच्यमानाः सन्ति इति चिन्तनीयमस्ति इति अहं भावयामि। अथवा स्वातन्त्र्येण पृथक्, नाम मूलम् अतिरिच्य परन्तु सूत्रसम्बद्धः विचारः स्वातन्त्र्येण क्रियमाणः अस्ति इति अपि भवितुमर्हति। लिङः सार्वधातुसंज्ञाप्यः अस्ति, तेन यासुटः इयादेशः वलिलोपः इति लिङि अपि प्रयोजनं, परन्तु लक्ष्यं न दर्शितम् इति मम भाति। यथा मूले तु अस्माभिः वर्धन्तु इति साधितं लोटि, विषण्विरे इति च लिटि साधितं। ततः नाम विधिलिङ्गः तु छन्दस्युभयतः इत्यत्र कोऽपि प्रयोगः नागतः इत्येव भाति। अस्तु, पश्यामः तर्हि इदानीम् अग्रे कः विचारः कृतः वर्तते, तं विचारं पठामः। सः विचारः भवति, व्याख्याता इङ्गितं करोति आदृ, मूले पश्यामश्चेत् आदृगमहन जनः किकिनौ लिट् च इति सूत्रं पठितम्। लकारार्थप्रकरणे इति स्मरामि। तत्र नाम कि अपि च किन् इत्येतौ प्रत्ययौ भवतः, तौ च लिड्वद् भवतः इत्युक्तम्। अतः तत्र द्वित्वादिकं सर्वं भवति। पपिः, बभ्रिः, जग्मिः, जघ्निः, जज्ञिः इत्यादीनि रूपाणि साधितानि। वार्तिकमपि तत्र पठितमासीत्, भवन्तः स्मरेयुः। अथ तत्रत्यः अयं सर्वो विषयः यदि स्मरणे अस्ति तर्हि अत्रत्यस्य विषयस्य अवगमनाय सरलता भविष्यति। मूले कथयति आदन्तात् ऋवर्णान्तात् गमादेशश्च एवं गमादेः च आदन्तात् ऋवर्णान्तात् गमादेः च किकिनौ स्तः, नाम किकिनौ इत्येतौ प्रत्ययौ स्तः, तौ च लिडवत्, एतौ लिडवत् भावं प्राप्नुतः। सम्यक् इति पठितं सूत्रं स्मारितं। व्याख्याता कथयति परार्थे प्रयुज्यमानाः शब्दाः वतिम् अन्तरेणापि वत्यर्थं गमयन्ति, गौरवाहिक इति वत् इत्याशयेन आहा लिड्वदिति किकिनौ भवतः। पुनः पठामः पङ्क्तेः आशयं च अवगन्तुं यत्नं कुर्मः। परार्थे प्रयुज्यमानाः शब्दाः ये भवन्ति वतिम् अन्तरेणापि, नाम वतिं विना अपि वत्यर्थं गमयन्ति। सम्यक्। गौरवाहिकः इति वत्, गौरवाहिक इत्यत्र यथा तथा। इत्याशयेन लिड्वदिति मूले उक्तवान् खलु, किकिनौ स्तः तौ च लिट्वत्, लिड्वद् भावं प्राप्नुवन्ति। नाम अतिदेशविषये एव निदर्शनं किमपि दृष्टान्तत्वेन स्वीकृतं वर्तते व्याख्यात्रा इति भाति। विशेषेण तु चिन्तनीयम्। किकिनौ भवतः लिट् प्रत्ययस्य भवतीत्ययमर्थस्तु न भवति। लिट् प्रत्ययस्य भवती इति अयमर्थस्तु न भवति। तथा हि सति लिट् किकिन एव ब्रूयात्, तथा परन्तु नोक्तवान् इति भावः। यथा सूत्रार्थः कृतः अथवा सूत्रविन्यासः कृतः वर्तते तद्वदेव तद्भवतु इति अभिप्रायः। ततः अग्रिमम् उदाहरणं प्रकृते पश्यामः। बभ्रिरिति इत्यस्ति।
बभ्रिर्वज्रं पपिः सोमं ददीर्घाः। अयं प्रयोगः साधनीयः अस्ति। भ्रियः इत्यस्मात् कि प्रत्ययान्तः अयं प्रयोगः। लीड्वद्भावात् द्वित्वं केन लिटिधातोरनभ्यासस्य इत्यनेन। किकिनोः थनि तिवादयस्तु न लिड्वदिति अतिदेशेन स्वरूपबाधेन एव कार्यातिदेशात् न लोकाव्ययनिष्ठा कर्तॄणाम् इति षष्ठीनिषेधे वज्रशब्दात् द्वितीया। क्व बभिर्वज्रं पपिः सोमं ददीर्घाः। सोमशब्दादपि तद्वदेव द्वितीया अवगन्तव्या खलु। दाधातोः अपि तद्वदेव किप्रत्ययान्तता द्रष्टव्या। ददिः गाः ददिः बभ्रिः वज्रं। तर्हि भ्रिय इत्यस्य तद् अभ्यासकार्यम् अपि च उरुदत्वम् इत्यादिकं सर्वम् अत्र द्रष्टव्यं भवति। एवं किल तत्र किं प्रत्ययः भवति कि प्रत्ययः भवति। कि इत्यस्य इ इति अवशिष्यते। लिडुद्भावे सति द्वित्वम् उरुत् हलादिशेषः जष्ट्वे सति बभ्र इ यणं भवति बभ्रि। विभक्तिकार्यकृते सति बभ्रिः इति भवति। एवमेव पपिः इत्यपि अस्ति खलु पाधातोः तद्भवति। द्वित्वादिकं सर्वं पूर्वं भवति। अभ्यासः न विस्मर्तव्यः ददिः इत्यपि। जग्मिर्युवा जग्मिरिति गमहान इति उपधालोपः। गम कि गम इ गम इ जगम इ उपधालोपः। तर्हि जग्म इ एवं खलु अभ्यासच्युत्वं श्चुत्वादिकं कृत्वा जग्मि इति भवति। नैव होहन्ते नृण्येषु नैव एतत्तु जघ्नि इत्यस्य विषये उच्यमानमस्ति। अस्तु जग्मिः इति तु सिद्धं। गमः न जनकन् इत्यादिना तत्र उपधालोपः द्रष्टव्यः। सम्यक्। ततः जघ्निर्वृत्रम् अमित्रियम्। प्रयोगः कः अस्ति। जघ्निः इति अस्ति। प्रकृते हन् धातुः भवति। हो हन्ते नृण्येषु इत्यनेन तत्र किमुक्तं कुत्वं भवति इति व्याख्यात्र कुत्वे विशेषः अत्र स्मारितः वर्तते। हन् धातोः कि प्रत्ययः लिडोद्भावः भवति। द्वित्वं हलादिशेषः कोश्च इत्यादिकं भवति। जहन् इ उपधालोपः गमः न जनकन् गसाम् इत्यादिना हो हन्ते नृण्येषु इत्यनेन घत्वेन जघ्न इ जघ्नि इति जायते। ततः जज्ञिः इति च वर्तते मूले। तत्र धातुः भवति जनी प्रादुर्भावे। कि प्रत्ययः प्रकृतसूत्रद्वारा भवति। आद्रिगमनजनः कीग्नौ लिट् च। अतः जन इ जन इ उपधालोपः गमः न जनखन गसाम् इत्यनेन जज्न इ स्तोश्चुनाश्चु जज्ञ इ जयोर्संयोगे ज्ञ जज्ञि पुनः विभक्तिकार्यकृते सति जज्ञिः इति च तत्र सिद्धं भवति। तदेव व्याख्याता अपि कथयति जयोर्ज्ञः इति। अग्रिममूलपङ्क्त्याः कृते अवतरणिकारूपेण पङ्क्तिं लिखति व्याख्याता। पठामः पश्यामः। ननु लिड्वद्भावे सति असंयोगाल्लिट् इत्येव सिद्धे कित्वकरणम् अनर्थकम्। एवं खलु इत्याशयनाः लिड्वद्भावादिति मूले लिड्वद्भावादेव सिद्धे ऋच्छेत्तृताम् इति गुणबाधनार्थं कित्वं व्याख्याता कथयति। असंयोगाल्लिट् इति कित्वं सिद्धमिति भावः। आदिति मुखसम्मुखार्थः दकारः न तु तकारः। क्व लिड्वद्भावादेव सिद्धे ऋच्छेत्तृताम् इति गुणबाधनार्थं कित्वम् इति पङ्क्तिः उक्ता खलु मूले।
नैव अयं विषयः वस्तुतः तदेव आदृगमहनजन किकिनौ लिट् च तत्र आद् इत्येतस्मिन् विषये वक्तुम् आरब्धवान् किञ्च ततुरिः जगुरिः इति यद् अग्रे उदाहरणद्वयं वर्तते तत्र सम्बन्धः वर्तते अस्याः पङ्क्तेः। इतः प्राक्तनः विषयः तु सम्पन्नः यत् ऋच्छितृतामपि गुणवाधनार्थं प्रकृते कित्वं किप्रत्ययस्य उक्तं वर्तते इति भावः। सम्यक्। आदिति मुखसुखार्थः दकारः इत्यतः अस्माभिः अग्रे इदानीं पुनः चिन्तनं कर्तव्यं वर्तते। किं कथयति चेत् आदृगम् आत् ऋगम् इत्यत्र आत् इत्यत्र मुखसुखार्थकः दकारः वर्तते, तकारः तु नास्ति। तेन तातपरत्वाभावात् नाम तपरस्तत्कालस्य इति विषयः उच्यते खलु, सः नास्ति अत्र विषयः। तात्परत्वाभावात् दीर्घस्यापि ऋकारस्य ग्रहणं तदाह ततुरिः इति। सम्यक्। जगुरिः इति तृप्लवनसन्तरणयोः गृ निगरणे आभ्यां किः द्वित्वात् परत्वात् बहुलं छन्दसि उत्वे प्राप्ते एवं खलु। द्विर्वचने चि इति निषेधात् उत्वाभावे द्वित्वम् उरदत्वम् उत्तरभ्योत्वम् उत्तरस्य उत्वम् इति नाम ततुरिः अपि च जगुरिः इति अनयोः रूपसिद्धिः उक्ता वर्तते। बहुलं छन्दसि इत्यनेन तत्र उत्वमपि उक्तं वर्तते। सूक्ष्मतया एकवारं ततुरिः जगुरिः इत्यनयोः रूपसिद्धिविषये विमर्शं कुर्मः। तत्र तृधातोः आदृगम् इत्यनेन कि प्रत्ययः भवति, तस्य लिड्वद्भावः भवति तृ इ। ततः धातोः द्वित्वं तृ तृ इ अभ्यासस्य उरुदत्वं तर् तृ इ हरादिशेषः ततृ इ बहुलं छन्दसि इत्यनेन ऋवर्णस्य स्थाने उकारः भवति, स च रपरसन् भवति। ततुर् इ ततुरि विभक्तिकार्ये कृते सति ततुरिः साक्षात् एवमेव गृ धातोः अपि भवति। परन्तु अयं किं कथयति व्याख्याता तृप्लवनसन्तरणयोः गृ निगरणे आभ्यां किः अस्तु द्वित्वात् परत्वात् बहुलं छन्दसि इत्युत्वे प्राप्ते द्विर्वचने चिति निषेधात् उत्वाभावे द्वित्वम् एवमेवं नाम आदौ द्वित्वं भवति। उरदत्वम् उत्तरस्योत्वं तदनन्तरम् उत्तरतः विद्यमानः यः ऋवर्णः वर्तते तस्य उत्वं भवति इति व्याख्यातुः अभिप्रायः अत्र अस्ति इति मम भाति। अतः अयं विशेषः नाम पूर्वं पठितस्य सूत्रस्य अत्र अन्यानि उदाहरणानि अत्र वेदं सम्मुखीकृत्य उक्तानि, वेदस्य उदाहरणानि अत्र उक्तानि। अतः आदृगमहनजनः किकिनौ लिट् च इत्येतस्य इति सूत्रगतः विशेषः सर्वोऽपि अत्र सम्पन्नः भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रे व्याख्याता इङ्गितं करोति तुमर्थे इत्युक्त्वा। तत्र समग्रं सूत्रं पठामः आदौ। तुमर्थे से सेन से असेन कसे कसेन अध्यै अध्यिन् गद्ध्यै कद्धिन् शद्ध्यै शद्धीन् तवै तवैं तवेनः इति भवति सूत्रम्। तत्र सूत्रस्य पदपरिचयः प्राप्तव्यः। तुमुनः अर्थः तुमर्थः वस्तुतः तुमर्थः तुम् इत्यनेन तुमुन् इत्यत्र गृहीतः वर्तते। तुमः अर्थः तुमर्थः तस्मिन् तुमर्थे षष्ठीविभक्तेः एकवचनं भवति। द्वितीयं पदं भवति से सेन से सेन् से कसेन अध्यै अद्धिन् गद्ध्यै कद्धिन् शद्ध्यै शद्धीन् तवै तवैं तवेनः इति प्रथमविभक्तेः बहुवचनान्तं भवति। इतरेतरयोगद्वन्द्वः अत्र भवति। केषां भवति चेत् तत्र से सेन् असे असेन क्से कसेन् अध्यै अध्यैन् कद्ध्यै कद्ध्यैन् शद्ध्यै शध्यैन् तवै तवैं तवेन् कथि सन्ति? से सेन् असे असेन्
क्से कसेन् अध्यै अध्यैं कध्यै कध्यैं शध्यै शध्यैं तवै तवें तवेन इति 16 सन्तीति भाति मम। पश्यामः। 15 सन्ति प्रायः, मया एकः अतिरिक्तः परिगणितः। भवतु नाम क्रमशः उदाहरणानि द्रष्टव्यानि, परन्तु सूत्रार्थः अपि द्रष्टव्यः। व्याख्याता कथयति तुमुनः अर्थः तुमर्थः तुमर्थो भावः। अस्तु, तेन भिन्नः विचारः आरब्धः वर्तते, परन्तु वयम् अत्र पश्यामश्चेत् नाम तुमुन् प्रत्ययस्य अर्थे धातोः सेसेन् इत्यादयः एते 15 प्रत्ययाः भवन्ति इति सूत्रस्य अर्थः अत्र ज्ञातव्यः। ततः व्याख्याता किं कथयति इति पश्यामः। ततः उदाहरणे प्रविशामः। तुमुनः अर्थः तुमर्थः भावः, नाम भावार्थः तस्य भवति। तुमुन् इति प्रत्ययस्य कः अर्थः? भावः। भावार्थे सः प्रत्ययः भवति। अग्रे कथयति ननु कर्तृकृत् इति वचनात् कर्तृतुमुनः विधानात् कथं भावः अर्थः इति चेत् शृणु। नाम भावार्थः कथं भवति चेत् अव्ययकृतो भावे, एतत् पूर्वं पठितमस्ति, इति वचनात् तुमुनो भावे विधानात्। भाष्यकृता इदमुच्यते। अव्ययकृतः ये वर्तन्ते प्रत्ययाः, ते प्रत्ययाः भावार्थे भवन्ति इति भावः। तुमर्थे 15 प्रत्ययाः भवन्ति, एते से सेन् इत्यादयः 15 प्रत्ययाः भवन्ति इति भावः। अस्तु, एकैकमादाय तत्र उदाहरणं पश्यामः। से इति प्रत्ययः वर्तते, तत्र वक्षेरायः इति दृश्यते खलु मूले। से इति उक्तवान्, नाम से इति प्रत्ययस्य उदाहरणमुच्यते इति तत्र शेषत्वेन अवगन्तव्यः अयं विषयः। सम्यक्। तर्हि वक्षेरायः इति भवति। तर्हि वच् धातोः से इति प्रत्ययः भवति, चोः इत्यनेन कुत्वं भवति, वक् से आदेशप्रत्ययोः इत्यनेन सकारस्य षकारः, कषयोः संयोगे क्ष इति भवति वक्षे, वक्तुम् इति अर्थः तत्र अवगन्तव्यः। इदानीम् अग्रे कथयति ग्रन्थकारः सेन्, नाम सेन् इति प्रत्ययस्य उदाहरणम् उच्यते अधुना। एवं खलु, तावामेषे, तावामेषे, एषे इति प्रयोगः साधनीयः। इणगतौ इति धातुः भवति, तस्मात् धातोः प्रकृते व्याख्यातुः वचनानि न पठितानि मया एकक्षणं। किं वदति? वक्षे इति वचः से कुत्वेषत्वम् अस्तु, कषयोः संयोगे क्षः अस्तु, एषे इति इणो गुणः, नाम इण् धातुः भवति, तस्मात् प्रत्ययः प्रकृते कः? से, सेन् इति प्रत्ययः, सः नित्, तस्य से इति अवशिष्यते। धातोः गुणः ए से, आदेशप्रत्ययोः इत्यनेन षत्वं भवति एषे, तावाम् एषे इत्येवं विग्रहः वर्तते। अतः नित्करणं कुतः तत् कथयति। नकारो णित्यादिर्नित्यम् इति आद्युदात्तार्थः, आद्युदात्तस्वरार्थः प्रकृते नकारः पठितः वर्तते इति भावः। समीचीनं। ततः आम्, अग्रे प्रत्ययो भवति असे, शरदो जीवसे धाः इत्यस्ति खलु। एते प्रत्ययाः छन्दसि प्रयुज्यन्ते, अतः छन्दसः एव, नाम वेदस्य एव उदाहरणानि अत्र उच्यमानानि सन्ति। शरदो जीवसे धाः, तर्हि जीवसे इति प्रयोगः साधनीयः। जीवप्राणधारणे इत्यस्मात् तुमर्थे से सेन से इत्यनेन असे इति प्रत्ययः भवति। जीव असे जीवसे तावदेव, जीवितुम् इति तादृशः अर्थः अत्र
द्रष्टव्यः। नाम तुमुनः अर्थः, तुमुनः च प्रत्ययस्य विविधाः अर्थाः ये भवन्ति ते सर्वेपि अस्माभिः पूर्वं पठिताः वर्तन्ते। तान् अर्थान् उपयुज्य वेदमन्त्रे अत्र अस्माभिः वेदमन्त्रेषु प्रकृते अस्माभिः सङ्गतिः द्रष्टुं शक्या। समीचीनम्। अग्रे असेन् इति नाम उदाह्रियते इति शेषः। नित्वात् आद्युदात्तः नाम नित् प्रत्ययकारणात् आद्युदात्तस्वरः भवति इति भावः। अस्य अपि जीवसे इत्येव उदाहरणं भवति। उदाहरणे भेदो नास्ति, परन्तु असे नित् नासीत्, असेन् नित् अस्ति। फलं जीवसे इत्यत्र आद्युदात्तस्वरः भवतु इति वर्तते। सम्यक्। ततः अग्रिमः प्रत्ययः वर्तते क्से इति प्रत्ययः। तस्य उदाहरणं दत्तमस्ति प्रेषे। सम्यक्। प्र इति उपसर्गपूर्वकात् इण धातोः तुमर्थे सेसेन इत्यनेन क्से इति प्रत्ययः भवति। स च कित् वर्तते, तस्य ए इति अवशिष्यते। प्र इसे एवं खलु। सार्वधातुकार्धधातुक इत्यनेन प्राप्तः गुणः क्ङिति च इत्यनेन न भवति, अतः क्से इति कित् वर्तते। तदेव च कथयति इणः से कित्वात् गुणः आदगुणः, कित्वात् गुणः आदगुणः तथा कथं वदति। प्रेषे इति अस्ति खलु, इणः से इति प्रत्ययः भवति। अस्तु, कित्वात् गुणः आदगुणः, कित्वान्न गुणः इति वक्तव्यमिति भाति मम। यतः सार्वधातुकार्धेन प्राप्तः गुणः न भवति मानव। अन्यथा प्र एसे इति स्यात्, पुनः वृद्धिरपि स्यात्। प्रैषे इति किमपि अनिष्टः प्रयोगः भवति। अतः कित्वान्न गुणः इति वक्तव्यमिति भाति। ततः आदगुणः इति कथनं तु युज्यते। यतः प्र इषे इति जाते ततः आदगुणः भवति, प्रेषे इति प्रयोगः सिद्धो भवति। ठीक, क्षन्तव्यः। अस्तु, तदनन्तरम् अग्रिमः प्रत्ययः वर्तते कसेन्। कसेन् गवाम् इव श्रियसे इति अस्ति। श्रियसे इति उदाहरणीयं वर्तते। प्रकृते श्रियसेवायाम् इति धातुः भवति, तस्य श्री इति अवशिष्यते। तुमर्थे सेसेन क्से इत्यनेन कसेन् इति प्रत्ययः भवति। कसेन् इत्येतस्य ककारस्य इति संज्ञा भवति, नकारस्यापि संज्ञा भवति, असे इति अवशिष्यते। श्री असे इत्यवस्थायाम् इयं नित्वात् आद्युदात्तः नाम इयं इति अचिष्णुभ्रुवान् धातुयोर्यम् इत्यनेन इयङादेशः भवति। श्रिय असे श्रियसे नित्वात् नित्यादिर्नित्यमित्यनेन आद्युदात्तत्वं भवति इति च उक्तम्। इह मन्त्रे मध्योदात्तः पठ्यते। तत्र बाहुलकात् प्रत्ययस्वरो बोध्यः। स्वरव्यवस्था बहुलग्रहणाधीना अत्र उच्यमाना वर्तते ग्रन्थकारेण। सम्यक्। अध्ययन् नाम प्रत्ययद्वयं युगपदुच्यमानं वर्तते। तत्र द्वयस्यापि प्रत्ययस्य एकमेव उदाहरणम् उच्यमानं वर्तते। नित् स्वरद्वारा प्रकृते आद्युदात्तत्वं भवति। तत् उक्तमेव अस्ति मूले पक्षे आद्युदात्तम् इति। तर्हि तत्र आम् जठरं प्रणध्यै इत्यस्ति खलु। प्रीणने इति धातुः तुमर्थशेषनित्यादिना अध्यै अध्ययन प्रत्ययः उभयोः अध्यै इत्येव भवति। नाम अध्ययन् इत्यस्यापि अध्यै इत्येव अवशिष्यते। अध्यै प्रणध्यै इति जायते। नित् पक्षे आद्युदात्तत्वं नित्यादिर्नित्यमित्यनेन भवति इत्येव प्रकृते विशेषः वर्तते। सम्यक्। अन्ये च प्रत्ययाः प्रकृते अवशिष्टाः वर्तन्ते। कद्धिः कद्धिन् इत्यादि प्रभृतयः। तान् प्रत्ययान् आदाय वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत्
अस्माभिः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यवणो विभुर्विजयतेतराम्। एवञ्च वैदिकी प्रक्रिया इत्यस्य प्रकरणस्य तृतीयस्य अध्यायस्य अस्माकं क्रमे षष्ठ एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।